सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृतः सर्वदक्षिंहः सन्दाता सन्निवान्तिरः अयो दुर्मर्षणः शास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्यसत्यपराक्रमः निमिषो निमिषश्रग्वे वाचस्पतिरुदारधीः अग्रणिर्ब्राह्मणे श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः संवर्तको मन्येरनिलो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वभुग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जन्मरुनारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्युतिः सिद्धार्थसिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषा हि ऋषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः